अभिवादे अहमस्मि विनाश पांडे अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः। जवाहरलाल नेहरू विश्वविद्यालय परिसरे देश विरोधी घोषोच्चारस्य आरोपे पलायितेषु पञ्च छात्रेषु उमर खालिदः अनिर्वाणश्चेति छात्रद्वयेन गतमध्यरात्रौ आरक्षिणां समक्षम् आत्मसमर्पणं विहितम्। अधिगतमित्रानुसारेण अवशिष्टाः त्रयः आरोपिणः विश्वविद्यालयपरिसरे एव वर्तन्ते, एतैः आत्मसमर्पणं विधास्यते इति सम्भाव्यते। दिल्ली उच्चन्यायालयेन निगडनात् विमुक्त्यर्थम् अन्तरिम साहाय्यप्रदानार्थं प्रत्याख्यानस्य केचन होरानन्तरं छात्रद्वयेन आत्मसमर्पणं विहितम्। खालिदः अनिर्वाणश्च अद्य न्यायाधीशस्य समक्षं प्रस्तोष्यते इति सम्भाव्यते। जेएनयू परिसर राष्ट्र विरोधी घोषोच्चारैः क्रुद्धाः मद्रास स्थितस्य भारतीय प्रविधि संस्थानस्य शिक्षकाः शैक्षिक संस्थानां दुरुपयोगात् विद्वेषात् च परित्रातुं राष्ट्रपतिम् अध्यार्थयन्। प्रोफेसर श्रीपद कर्मलाकरस्य नेतृत्वे भारतीय प्रविधि संस्थान मद्रासस्य 56 शिक्षकाः राष्ट्रपतिं प्रणव मुखर्जिनं पत्रं विलिख्य उच्चशिक्षणसंस्थानेषु उत्पन्न विद्वेषस्थिति विषये गंभीरा चिन्ता प्रकटिता। एतैः शिक्षकैः निगदितं यत् तैः बौद्धिक स्वतन्त्रता समर्थ्यते, परन्तु एतादृशी स्वतन्त्रतायाः प्रयोगः वातावरणं दूषयितुं नैव भवेत्। INS अरिहन्त इत्याख्यः भारतस्य प्रथमः न्यूक्लियर आर्म सबमरीन इति पोतः प्रयोगाय सञ्जितोऽस्ति। नातिचिरमेव अस्य सफलं परीक्षणं सम्पादितम्। अनेन युद्धपोतेन जलान्तःवर्तिभागात् जलतलात् च नाभिकीय प्रक्षेपास्त्रं प्रक्षेप्तुं शक्यते। संप्रति द्रुतवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना आयव्ययपत्रकीयं सत्रं महत्वाधायि वर्णितम्। तेनोदीरितं यत् रचनात्मिक आलोचना सत्करिष्यते। श्रीनरेन्द्रमोदी गतदिने भारतीय प्राशासनिक सेवायाः 25 वर्षीयान् प्रशिक्षु अधिकारिणः अमिलत्। अधिकारिभिः सह सम्भाषणक्रमे प्रधानमन्त्रिणा उदीरितं यत् निर्णयादानक्रमे निर्धनतं जनस्य कल्याणसम्बद्धं महात्मा गान्धिनः मूलमन्त्रं तैः अवधातव्यम्। हरियाणायां जाट प्रदर्शनकारिभिः आन्दोलनं समापितम्। जाटान्दोलनविषये हरियाणा उच्चन्यायालयेन सोमवासरं यावत् स्थितिविवरणं प्रस्तोतुं हरियाणा प्रशासनं निर्दिष्टम्। गतदिने हरियाणा मुख्यमन्त्रिणा मनोहरलाल खट्टरेण आन्दोलन दुष्प्रभावितस्य रोहतकस्य यात्रा विहिता, तेन मृतकानां परिजनेभ्यः क्षतिपूर्ति राशिः प्रदातुम् उद्घोषितम्। मध्यप्रदेश मुख्यमन्त्री शिवराज सिंह चौहानः अभियान्त्रिकी चिकित्सकीय संस्थानानि समेत्य शासकीय महाविद्यालयेषु अनुसूचित जातीय छात्रेभ्यः निःशुल्क शिक्षा प्रदानार्थम् उद्घोषितम्। तेनोदीरितं यत् कश्चिदपि छात्रः आर्थिक कारणात् शिक्षायाः वञ्चितः न भवेत्, एतदर्थं पदक्षेपोऽयं विहितोऽस्ति। आयादधिक सम्पत्ति सन्धारण प्रकरणे तमिलनाडु मुख्यमन्त्रिणः जयललितायाः निर्दोष प्रमाणीकरणस्य उच्चन्यायालयस्य आदेशं विरुध्य सर्वोच्चन्यायालये गतदिने वादश्रवणं प्रारब्धम्। कर्णाटक प्रशासनस्य अधिवक्त्रा प्रोक्तं यत् असौ प्रकरणे अस्मिन् प्रतिदिनं वादश्रवणं समीहते। 21-20 वर्षीय महानिर्वाचनेषु वोट वेरिफायर पेपर ऑडिट ट्रायल इति यन्त्रं मतदातॄणां सर्वविध आशंकाः पाकरिष्यति। मुख्य निर्वाचन आयुक्तेन एतत् समुदीरितम्। गतदिने पाकिस्तान संसद पूर्णरूपेण सौरऊर्जा संचालित प्रथमं भवनं संवृत्तम्। प्रधानमन्त्रिणा नवाज शरीफेन अस्य शुभारम्भो विहितः। फिजी देशे दुरापन्नेन भीषण झंझावातेन मृतकानां संख्या समेध्य 39 मिता संजाता, तत्र सुरक्षा साहाय्य कार्याणि सजवं प्रवर्तन्ते। एशिया चषक क्रिकेट स्पर्धा अद्य बांग्लादेशे समारभते। प्रथमा स्पर्धा भारत बांग्लादेशयोर्मध्ये। वयम् अस्मत् दर्शकान् स्मारयामः यत् अद्य अपराह्णे सार्धत्रिवादने वार्तावली इति साप्ताहिक संस्कृत पत्रिकायाः पुनः प्रसारणं भविष्यति। दृष्ट्वा तु छात्रमथ कक्ष निरीक्षकस्तं ऊचे यदा किमपि तं प्रतिरोद्धु कामः। वार्ता संस्करण में तत्सम्पद्यते अधुना अभिनव वार्ता भेष पुनः उपस्थास्यामः।
भूयात् तावत् मङ्गलम्।